नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः द्वादिप्रकरणपाठे अद्य नवतितमे द्वानवतितमे एकनवतितमः पाठः गतः। द्वानवतितमे पाठे भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे रूठ लूठ उठ उपघाते ऊठ इत्येके इति धातु चतुष्टय पर्यन्तं केषाञ्चित् धातूनां रूपाणि निगदितानि। ततः अग्रे अद्य पीठ धातुम् आरभ्य यथाशक्यं केषाञ्चित् धातूनां रूपाणि उच्यन्ते। तत्र पीठ हिंसा संक्लेशनयोः द्वयोः अर्थयोः वर्तते। पीठ धातु हिंसायां संक्लेशने अधिक क्लेशने लघुपदः वर्तते। अतः उपधा गुणो भविष्यति। शबादिषु प्रत्ययेषु परतः लटि पेठति पेठतः पेठन्ति पेठसि पेठथः पेठथ पेठामि पेठावः पेठामः। लिटि पिपेठ पिपिठतु पिपिठु पिपेठिथ पिपिठथु पिपिठ पिपेठ पिपिठिव पिपिठिम। लुटि पेठिता लृटि पेठिष्यति लोटि पेठतु लङि अपेठत विधिलिंगि पेठेत आशीर्लिंगि पिठ्यात लुङि अपेठित लृङि अपेठिष्यात्। षठ कैतवे च षठ इति धातुः वर्तते। षठे शाठ्यं समाचरे षठ शब्दः अस्मादेव धातोः आगतः। षठः कितवः धूर्तः प्रपंची पुरुषः। अस्य धातोः अर्थत्रयं जातं। हिंसा अपि अर्थः संक्लेशनम् अपि अर्थः कैतवम् अपि अर्थः। धूर्तता व्यवहारः कैतवम्। अस्य रूपाणि लटि षठति षठतः षठन्ति लिटि शशाठ शेठतु शेठुः शेठिथ शेठथु शेठ शशाठ शशठ शेठिव शेठिम। लुटि शठिता लिटि शठिष्यति लोटि शठतु लङि अशठत विधिलिंगि शठेत आशीर्लिंगि शठ्यात् लुङि अशाठीत अशठीत लृङि अशठिष्यात्। शुठ प्रतिघाते अयं लघुपदः घात प्रतिघाते अर्थे वर्तते। लघुपदत्वात् उपधा गुणो भवति। लटि शोठति शोठतः शोठन्ति लिटि शुशोठ शुशुठतु शुशुठुः शुशोठिथ शुशुठथु शुशुठ शुशोठ शुशुठिव शुशुठिम। लुटि शोठिता लिटि शोठिष्यति लोटि शोठतु लङि अशोठत विधिलिंगि शोठेत आशीर्लिंगि शुठ्यात् लुङि अशोठित लृङि अशोठिष्यात्। शुठि इति स्वामी स्वामी नामकः यः आचार्यः सः सुठ इत्यस्य स्थाने शुठि इति इदितं धातुं पठति। ऋत्वात्नुमागमे तस्य लटि शुण्ठति लिटि शुशुण्ठ लुटि शुण्ठिता लिटि शुण्ठिष्यति लोटि शुण्ठतु लङि अशुण्ठत विधिलिंगि शुण्ठेत आशीर्लिंगि शुण्ठ्यात् लुङि अशुण्ठित लृङि अशुण्ठिष्यात् इति रूपाणि भवन्ति। कुठि च
कुठी धातुरपि वर्तते प्रतिघाते अर्थे इदित्वात् नुमागमे कुंठ धातुर्भवति तस्य रूपाणि लटि कुंठति कुंठा शब्दः अपि अस्मादेव धातोः सिद्धः लिटि चुकुंठ चुकुंठतु चुकुंठु लुटि कुंठिता लिटि कुंठिष्यति लोटि कुंठतु लङि अकुंठत विधिलिंगि कुंठेत आशीर्लिंगि कुंठ्यात लुङि अकुंठित लिंगि अकुंठिष्यात लुठि आलस्ये प्रतिघाते च स्तेये अर्थे अपि गतः रुटि लुटि स्तेये रुठि लुठि इत्येके अयं धातुः स्तेये अर्थे अपि वर्तते किंच आलस्ये अपि वर्तते प्रतिघाते अपि वर्तते रूपाणि पूर्वमपि उक्तानि पुनरपि एकैकं प्रतिलकारं वदन्तु लटि लुण्ठति लिटि लुलुण्ठ लुटि लुण्ठिता लिटि लुण्ठिष्यति लोटि लुण्ठतु लङि अलुण्ठत विधिलिंगि लुण्ठेत आशीर्लिंगि लुण्ठ्यात लुङि अलुण्ठित लिंगि अलुण्ठिष्यात् हिंदी भाषायां टकारान्तस्य प्रयोगो भवति लूटना अयं संस्कृत भाषायां टकारान्तः अपि अस्ति रुटि लुटि ठकारान्तः अपि अस्ति रुठि लुठि डकारान्तः अपि अस्ति रुडि लुडि उपरि उक्तम् शुठि शोषणे शोषणे अर्थे शुठि धातुः वर्तते शुण्ठी शोषयित्वा एव शुण्ठी निर्माणं भवति तत्र कस्य शोषणं भवति कस्य पदार्थस्य शोषणं कृत्वा शुण्ठी इति निर्माणं भवति न जानन्ति शुण्ठी किं भवति इति न जानन्ति शोठ हिंदी भाषायाम् उच्यते किं शोष्यते शोठ निर्माणार्थं किमल्या शोषणेन शुण्ठं भवति शुण्ठी भवति न जानन्ति चायं पिबन्ति चाय मध्ये किं रसं प्रक्षिपन्ति स्वादवर्धनाय इलायची एलां तु प्रक्षिपन्ति अन्यत् किमपि प्रायः प्रतिदिनं विशेषतः शैत्यकाले तस्य शोषणेन भवति शुण्ठी लटि शुण्ठति लिटि शुशुण्ठ लुटि शुण्ठिता लिटि शुण्ठिष्यति लोटि शुण्ठतु लङि अशुण्ठत विधिलिंगि शुण्ठेत आशीर्लिंगि शुण्ठ्यात् लुङि अशुण्ठित लिंगि असुण्ठिष्यात् अग्रे रुठि लुठि गतौ एतौ धातु पुनः आगतौ पूर्वं स्तेये अर्थे उक्तौ इदानीं गतौ अर्थे उच्यते इदित्वात् नुमि लटि रुण्ठति लुण्ठति लिटि रुरुण्ठ लुलुण्ठ लुटि रुण्ठिता लुण्ठिता लिटि रुण्ठिष्यति लुण्ठिष्यति लोटि रुण्ठतु लुण्ठतु लङि अरुण्ठत अलुण्ठत विधिलिंगि रुण्ठेत लुण्ठेत आशीर्लिंगि रुण्ठ्यात् लुण्ठ्यात् लुङि अरुण्ठित अलुण्ठित लिंगि अरुण्ठिष्यात् अलुण्ठिष्यात् बहुषु अर्थेषु एतौ धातु उक्तौ अत्र ग्रन्थे स्तेये अपि
गतौ अपि आलस्ये अपि प्रतिघाते अपि बहुषु अर्थेषु स्तः। चुड्ड भावकरणे, भावकरणं किं भवति? भावकरणम् अभिप्राय सूचनम्, अभिप्रायाविष्करणं। मम मनसि किं वर्तते, मम अभिप्रायः कः अस्ति, अस्य भावस्य प्रकाशनं भवति चुड्डनं। चुड्ड धातुः वर्तते, तस्य लटि चुड्डति, लिटि चुचुड्ड, चुचुड्डतु, चुचुड्डुः, लुटि चुड्डिता, दृटि चुड्डिष्यति, लोटि चुड्डतु, लङि अचुड्डत्, विधिलिङि चुड्डेत्, आशीर्लिङि चुड्यात्, लुङि अचुड्डीत्, लृङि अचुड्डिष्यात्। चुड्डति चुचुड्ड इति रूपद्वयम् उक्तम् अत्र। अड्ड अभियोगे, अभियोगः आरोपणम्, अभियोगे अर्थे वर्तते अड्ड धातु। लटि अड्डति, लिटि आड्ड, आड्डतु आड्डु, आनड्ड, आनड्ड आनड्डतु आनड्डु। अयं द्विहल् वर्तते, द्विहल्त्वात् अभ्यासे अकारस्य अत आदेः इति दीर्घे कृते तस्मान् नुड् द्विहलः इति सूत्रेण धातोर् नुडागमो भवति, टित्वात् आदिर्भवति। आन अड्ड सम्मिलने आनड्ड, आनड्ड आनड्डतु आनड्डुः। अत्र लिखितमपि वर्तते आनड्ड इति। आनड्डिथ आनड्डथुः आनड्ड, आनड्ड आनड्डिव आनड्डिम, लुटि अड्डिता, दृटि अड्डिष्यति, लोटि अड्डतु, लङि आड्डत्, आडागमे आट्टश्च इति वृद्धौ, विधिलिङि अड्डेत्, आशीर्लिङि अड्यात्, लुङि आड्डीत्, लृङि आड्डिष्यत्। अड्ड अभियोगे अड्डति आनड्ड। कड्ड कार्कश्ये, कर्कशस्य भावः, कार्कश्यं कर्कश व्यवहारः, तत्र अर्थे वर्तते कड्ड धातु। लटि कड्डति, लिटि चकड्ड, चकड्ड चकड्डतु चकड्डु, लुटि कड्डिता, लिटि कड्डिष्यति, लोटि कड्डतु, लङि अकड्डत्, विधिलिङि कड्डेत्, आशीर्लिङि कड्यात्, लुङि अकड्डीत्, लृङि अकड्डिष्यात्। चुड्डादयस्त्रयोदोपधाः, चुड्ड अड्ड कड्ड एतेषु धातुषु उपदेशे उपधायां दकारो वर्तते। दकारस्य ष्टुत्वेन डकारः संजातः, परः वर्णः डकारः अस्ति, तत्सन्निधाने तवर्गस्य दकारस्यापि ष्टुत्वेन डकारो भवति। अतः चुड्ड अड्ड कड्ड इति रूपं भवति। दकारोपधस्य फलं किं? डकारोपधः एव पठ्यताम्। दशसु लकारेषु रूपाणि तु समानानि एव भवन्ति। दकारोपधो वा भवतु, डकारोपधो वा भवतु, चुड्डति अड्डति कड्डति चुचुड्ड चकड्ड आनड्ड इत्यादि रूपाणि सर्वेषु लकारेषु समानानि एव भवन्ति, रूपभेदस्तु नास्ति। अतः किमर्थं दकारोपधः पठ्यते इति प्रश्ने उत्तरम् उच्यते किम्? दोपधाः तेन तेन दोपध पाठेन किं भवति? क्विपि चुत् अत् कत् इत्यादि रूपाणि भवन्ति। एभ्यः धातुभ्यः चुड्ड अड्ड कड्ड एभ्यः कर्तरि क्विपि प्रत्यये सर्वधातुभ्यो भवति। क्विपि प्रत्यये क्विपः सर्वापहारी लोपो भवति। तत्र कोऽपि वर्णः नैव अवशिष्यते। पकारस्य इत् संज्ञा हलन्त्यं सूत्रेण
ककारस्य इति संज्ञा लशक्व तद्धिते इत्यनेन इकारः उच्चारणार्थः स्वयमेव याति। यथा वाहनं गृहं प्रापयति दक्षिणां गृहीत्वा निवर्तते तथैव उच्चारणम् एव फलम् अस्य। उच्चारणं कारयित्वा याति। अवशिष्टः कः? वकारः अपृक्तः। अतः तस्य अपृक्तस्य वेरप्रक्तिस्य इत्यनेन लोपः। किमपि अत्र अवशिष्यते नहीं। अयमेव उच्यते सर्वापहारी लोपः। सर्वः अपह्रियते यत्र तादृशः। क्विपि लुप्ते धातुमात्रम् अवशिष्यते प्रत्ययलक्षणेन कृदन्तत्वात् तस्य धातोरेव प्रातिपदिक संज्ञा भवति। प्रातिपदिकत्वात् सुबुत्पत्तिर्भवति। प्रथमैकवचने सौ अनुबंध लोपे चुड्ड स अड्ड स कड्ड स। अत्र सकारस्य हल् ज्ञाभ्यो दीर्घात् सूतिस्य प्रक्तम हल् इति हलन्तात् परस्य सकारस्यापि लोपो भवति। सकार लोपे जाते प्रत्ययलक्षणेन पदत्वे पदान्तः कः? डकारः। तस्य डकारस्यापि लोपो भवति। केन? सूत्रं वक्तव्यं। डकारस्य लोपः केन भवति? धातोः डकारस्य चुटु इति लोपो भवति। संयोगान्तस्य लोपः। पदत्वम् उक्तं तर्हि नागतं बुद्धौ प्रत्ययलक्षणेन सुबन्तत्वं पदत्वम् आदाय पदान्तस्य पदान्तः कः? डकारः। चुड्ड अड्ड कड्ड इति पदं जातं प्रत्ययलक्षणेन सुबन्ततया। तस्य पदस्य अन्त्यः कः? डकारः। तस्य डकारस्यापि लोपो भवति। डकार लोपे संजाते किम् अवशिष्टम्? चुड्ड इत्यत्र चुद्, अड्ड इत्यत्र अद्, कड्ड इत्यत्र कद्। तस्य दकारस्य चर्त्वे चर्त विकल्पे किं रूपं भवति? चुत् अत् कत्। चर्त्वं विकल्पेन भवति। केन भवति चर्त्वं? दकारस्य चर्त्वं केन सूत्रेण भवति? रामात् इत्यत्र दकारस्य जस्त्वं दकारस्य स्तुत्वं दकारस्य चर्त्वं केन सूत्रेण भवति? वावसाने। अवसाने अपि जलां चरो भवति। चरो भवन्ति। जलां चरो भवन्ति। दकारस्य चर्तुपक्षे किं? चुत् अत् कत्। चर्त्वा भावे चुद् अद् कद् एतानि रूपाणि भवन्ति। कदा भवन्ति? यदा एते धातवः दकारोपधाः सन्ति। यदि डकारोपधाः एव स्युः तदा अन्ते डकार लोपे चुड् अड् कड् इति स्यात्। तस्य डकारस्य चर्त्वे चुट् अट् कट् इति स्यात्। रूपभेदः स्यात्। इष्टं रूपम् अस्ति चुत् अत् कत् तदर्थं। किञ्च अड्ड इत्यत्र एतादृशं समाधानं पूर्वमपि कृतं। पूर्वमपि एतादृशः दकारोपधः धातुः आगतः। कः? तु पूर्वमपि आगतः। तत्र समाधानम् उक्तम्। अट्ट धातुः अस्ति। अट्ट तत् सोऽपि दोपधः अस्ति। तत्रापि दोपधपाठस्य फलम् उक्तं। फलम् उक्तं न स्मर्यते। शनि अट्टि तिष्ठते। दकारोपधस्य फलं भवति अट्टि तिष्ठते। धातोः शनि सनः इडागमे द्वित्वे कर्तव्ये
अजादेर द्वितीयस्य इति सूत्रेण आदिः यः अच् अकारः तस्य द्वित्व निषेधे तत्र उपदेशे दकारः अस्ति, अतः दकारस्य नन्द्राः संयोगादयः इत्यनेन दकारस्यापि द्वित्व निषेधे। द्वित्वं कस्य भवति? ड इ स, अट् इत्यत्र ट इ स इत्यस्य ट इ स इत्यस्य भवति द्वित्वम्। अद् टिस् टिस् इति रूपं भवति। अभ्यासे हलादिशेषे अद् टी टिस् इति भवति। दकारस्य पुनः ष्टुत्वेन डकारे चत्वेन टकारे किं रूपं जायते? अट्टि टिषति, अट्टि टिषति, अट्टि टिषते। आत्मनेपदी अस्ति तर्हि अट्टि टिषते। तथैव अत्रापि वक्तुं शक्यते अड्ड धातुः सनि, सनि सनः इडागमे सन्नङोः इति धातोर्द्वित्वे कर्तव्ये अजादिरस्ति अड्, तत्र अकारस्य द्वित्व निषेधः अजादिर्द्वितीयस्य इत्यनेन। द्वितीयस्य एकाचः द्वित्वं भविष्यति, न तु प्रथमस्य। द्वितीयस्य एकाचः द्वित्वे कर्तव्ये कस्य भविष्यति? दकारस्य निषेधो भविष्यति, नन्द्राः संयोगादयः इत्यनेन। द ड संयोगः वर्तते, संयोगादि दकारः, तस्य द्वित्व निषेधे द्वित्वं भवति ड इ स डिस् इत्यस्य। डिस् इत्यस्य द्वित्वे कृते अद् डिस् डिस्, अत्र अभ्यासे हलादिशेषे अद् डि डिस् दकारस्य ष्टुत्वे अड्डि डिस् अयं धातुः जातः। तस्मात् धातोः लटि लकारे अड्डि डिशति इति रूपम्। यदि डोपधः स्यात् तर्हि संयोगादेः डकारस्य तु द्वित्व निषेधो नास्ति, तर्हि डकारद्वय सहितस्य ड ड इस् इत्यस्य द्वित्वं स्यात्। तर्हि किं रूपं स्यात्? अडिड्डिशति। यथा अट् इत्यत्र उक्तं तथैव अत्रापि ज्ञातव्यम्। तदोपद पाठस्य फलानि उक्तानि। अग्रे क्रीड्रि विहारे, क्रीडायाम् अर्थे प्रायेण अयमेव धातुः लोके प्रयुज्यते। पूर्वं तु अनेके धातवः उक्ताः क्रीडायां, खेल्रि इत्यादयः, तेषां प्रयोगः तथा प्राचुर्येण न भवति यथा अस्य क्रीड् धातुः। क्रीडति, क्रीडति, क्रीडतः, क्रीडन्ति, क्रीडसि, क्रीडतः, क्रीडतः, क्रीडामि, क्रीडावः, क्रीडामः। हिंदी भाषायाम् अपि अयमेव धातुः गृहीतः, क्रीडा। क्रीडा खेलता है, खेलति, सोपि गृहीतः अस्ति, परन्तु अस्य विशेषेण प्रयोगः भवति। क्रीडा प्रतियोगिता। लिटि चिक्रीड, चिक्रीडतु, चिक्रीडु, चिक्रीडिथ, चिक्रीडतु, चिक्रीड, चिक्रीड, चिक्रीडिव, चिक्रीडिम। लुटि क्रीडिता, लिटि क्रीडिष्यति, लोटि क्रीडतु, लङि अक्रीडात्, विधिलिङि क्रीडेत्, आशीर्लिङि क्रीड्यात्, लुङि अक्रीडीत्, लिङि अक्रीडिष्यत्। तुड्रि तोडने, तोडने सएव धातु सएव अर्थ। तुड धातु अर्थ का तोडनम्। हिंदी भाषायामपि तोडन उच्यते। तत्र ड इत्यस्य स्थाने ळ इति प्रयोगो भवति भाषांतर प्रभावात्। हिंदी भाषायाम् अन्य भाषायाः प्रभावेण ऋ ध्वनिः भवति। तोडना। यथा पुष्पाणि तोड्यन्ते, वृन्तात् पृथक् कृत्य पुष्पाणां यत् चयनं तद् भवति पुष्पाणां तोडनं। तुड्रि तोडने लघुपदः अस्ति, उपधा गुणो भवति। लटि तोडति,
तोड़ति तोड़तः तोड़न्ति तोड़सि तोड़थः तोड़थ तोड़ामि तोड़ावः तोड़ामः लिटि तुतोड़ा तुतुडतुः तुतुडुः तुतुडिथ तुतुडतुः तुतुडा तुतोड़ा तुतुडिव तुतुडिमा लुटि तोडिता तोडितारौ तोडितारः तोडितासि तोडितास्था तोडितास्थ तोडितास्मि तोडितास्वः तोडितास्मः लिटि तोडिष्यति तोडिष्यतः तोडिष्यन्ति तोडिष्यसि तोडिष्यसि तोडिष्यामि तोडिष्यावः तोडिष्यामः लोटी तोड़तु तोड़तात तोड़ताम तोड़न्तु तोड़ा तोड़तात तोड़तम तोड़ता तोड़ानि तोड़ावः तोड़ामः पुष्पाणि तोड़ इत्युक्ते जनाः अवगच्छन्ति हिंदी भाषायां तोड़ इति वदति हिंदी भाषा नास्ति शुद्धं संस्कृतम् अस्ति पुष्पाणि तोड़ फलं तोड़ कस्य लकारस्य प्रयोगः उक्तः लोट लकारस्य लङि अतोडत अतोडताम अतोडन अतोडः अतोडतम अतोडत अतोडम अतोडाव अतोडाम विधिलिंगि तोडेत तोडेताम तोडेयुः तोडे तोडेतम तोडेत तोडेयम तोडेव तोडेम आशीर्लिंगि तुड्यात् तुड्यास्ताम तुड्यासुः तुड्याः तुड्यास्तम तुड्यास्त तुड्यासम तुड्यास्व तुड्यास्म लुङि अतोडित अतोडिष्टाम अतोडिषुः अतोडिः अतोडिष्टम अतोडिष्ट अतोडिशम अतोडिस्व अतोडिस्म लिंगि अतोडिष्यत् इत्यादि तूड्रि इत्येके केषाञ्चित् मते अयं दीर्घोपधः अस्ति तन्मते लटि तूडति लिटि तुतोड तुतूड तुतूडतु तुतूडुः लुटि तूडिता लिटि तूडिष्यति लोटि तूडतु लङि अतूडत विधिलिंगि तूडेत आशीर्लिंगि तूड्यात् लुङि अतूडीत लिंगि अतूडिष्यत् हुड्रि हुड्रि होड्रि गतौ सर्वे गत्यर्थकाः सन्ति उड धातुः लटि होडति लिटि जुहोडा जुहुडतु जुहुडुः लुटि होडिता लिटि होडिष्यति लोटि होडतु लङि अहोडत विधिलिंगि होडेत आशीर्लिंगि हुड्यात् लुङि अहोडीत लिंगि अहोडिष्यत् हुड्रि धातुः लटि हुडति लिटि जुहुड जुहुडतु जुहुडुः लुटि हुडिता लिटि हुडिष्यति लोटि हुडतु लङि अहुडात विधिलिंगि हुडेत आशीर्लिंगि हुड्यात् लुङि अहुडीत लिंगि अहोडिष्यत् होड्रि धातुः लटि होडति लिटि जुहोड जुहोडतु जुहोडुः अस्य होड्रि धातुः हुड्रि धातोश्च रूपाणि लिट् लकारं विहाय आशीर्लिंग लकारं च विहाय अन्येषु लकारेषु समानानि एव भवन्ति द्वयोः लकारयोः एव भेदः भवति एकः लिटि लकारे हुड् धातोस्तु जुहोड जुहुडतु जुहुडुः होड्रि धातुः जुहोड जुहोडतु जुहोडुः एवं आशीर्लिंगि हुड् धातुः हुड्यात् हुड्यास्तां हुड्यासुः होड्रि धातुः होड्यात् होड्यास्तां होड्यासु अयं भेदः अन्येषु लकारेषु समानानि द्वयोः रूपाणि हुड्यात् हुड्यात् होड्यात् इति यत्र रूपभेदः अस्ति तत्र उक्तम् रौड्रि अनादरे रौड् धातोः अनादरे अर्थे प्रयोगो भवति लटि रौडति लिटि रुरौड रुरौडतु रुरौडुः लुटि रौडिता लिटि रौडिष्यति लोटि रौडतु लङि अरौडात् विधिलिंगि रौडेत आशीर्लिंगि रौड्यात् लुङि अरौडीत लिंगि अरौडिष्यत् रोड्रि लोड्रि उन्मादे उन्मादः चित्तविभ्रमः तत्र द्वयोः प्रयोगः रोड धातुः रोडति लोट धातुः लोडति लटि लिटि रुरोड रुरोडतु रुरोडुः लोट धातुः लुलोड लुलोडतु लुलोडुः लुटि रोडिता लोडिता लिटि रोडिष्यति लोडिष्यति लोटि रोडतु लोडतु लङि अरोडत अलोडात् विधिलिंगि रोडेत लोडेत आशीर्लिंगि रोड्यात् लोड्यात् लुङि अरोडीत अलोडीत लिंगि अरोडिष्यात् अलोडिष्यात् टवर्गीयान्ताः पूर्णतां यान्ति पूरयितव्याः अड उद्यमे उद्यमे अर्थे अट धातुः अस्ति लटि अडति लिटि आड अयं द्विहल् नास्ति अतः अस्य अनुरागमो न भवति आड आडतुः आडुः लिटि अडिता
लुटी लुटी अडिता लृटी अडिष्यति लोटी अडतु लंगी आडत विधिलिंगी अडेत आशीर्लिंगी अड्यात लुंगी आडीत लिंगी आडिष्यत लड बिलासे बिलासे अर्थे लड धातु वर्तते हिंदी भाषायां लाडो इत्युच्यते वात्सल्याधिक्यं यां प्रति भवति सा सुता लाडो इति शब्देन संबोध्यते लड धातु रूपाणी लड लटी लडति लिटी ललाड लेडतु लेडु लुटी लडिता लिटी लडिष्यति लोटी लडतु लंगी अलडत विधिलिंगी लडेत आशीर्लिंगी लड्यात लुंगी अलाडीत अलडीत लिंगी अलडिष्यत डलयोर ललयोश्च डलयोर डलयोर लरयोश्च इति भाव्यम् लरयोश्च इति पाठेन भाव्यम् ललयो इति न ललयो इति कथं स्यात् लकारस्तु एकः एव वर्णः वर्णद्वयं तु नास्ति अतः कथं तयोः अभेदः इति वक्तुं शक्यं लरयोः इत्यस्ति डलयोः लरयोश्च एकत्वस्मरणात् ललति इति स्वाम्यादयः केचन आचार्याः वदन्ति यत् डकारस्य लकारस्य च मध्ये भेदो नास्ति यत्र डकारः प्रयुज्यते तत्र तत् स्थाने लकारः अपि प्रयोक्तुं शक्यः यथा लड इत्यत्र डकार स्थाने लल इत्यपि धातुः इति स्वाम्यादयः आचार्याः वदन्ति तथैव ल र अनयोः अपि अभेदोपचारो भवति लकारस्य स्थाने र वर्णः प्रयुज्यते मैथिली भाषायां तो प्राचुर्येण लकारस्य स्थाने लकार प्रयोगाः दृश्यन्ते उदाहरणेन हिंदी भाषायां मूल शब्दः प्रयुक्तो भवति संस्कृत शब्दस्य शब्दः अस्ति मूल शब्दः मैथिली भाषायां मूल इत्यस्य स्थाने मूर इत्युच्यते मूर लस्य स्थाने रः उच्यते मूर शब्दस्य अर्थद्वयम् मूर अर्थात् मूलधनम् अपरः मूर शब्दस्य अर्थः मूली एवं बहवः शब्दाः सन्ति शाला सार झोला झोरा केला केरा अनेके शब्दाः सन्ति तत्र लस्य स्थाने रः प्रयुज्यते स्वाम्यादीनां मते लल धातोः रूपाणि लटि ललति लिटि ललाल लेलतु लेलुः लुटि ललिता लृटि ललिष्यति लोटि ललतु लंगी अललत विधिलिंगी ललेत आशीर्लिंगी लल्यात लुंगी अलालित अललित लिंगी अललिष्यात् भवतु अत्रैव पाठविरामः ओम शांति शांति शांति।